श्रीमन्नारायणीयं दशकम् 57 प्रलम्बासुरवधः प्रलम्बासुरवधम् श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द राम सखः क्वापि दिने कामद भगवन् गतो भवान् विपिनं सूनुभिरपि गोपाणां धेनुभिरपि संवृतो लसद्वेषक सन्दर्शयन् बलाय स्वैरं बृन्दावनश्रियं विमलां काण्डीरैः सह बालैर्बाण्डीरकम् आगमो वटं क्रीडन् तावत्तावकनिधनस्पृहयालुः गोपमूर्तिरदयालुः दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यविजानन् इव तेन समं निबद्ध सौहार्दः वटनिकटे पटुपशुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्गं बलभद्रकं भवत्कमपि त्वद्बलवीरं दैत्यं त्वद्बलगतम् अन्वमन्यता भगवन् कल्पितविजेतृवकणे समरे परयूतगं स्वदयिततरं श्रीरामाणमदत्ताः पराजितो भक्तदासतां प्रतयन् एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमाणेषु रामविजितः प्रलम्बो जहारतं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमबरे दैत्यस्वरूपमागाद्यत् रूपात् सखि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोस्त्वन्मुखम् आलोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवाणेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेव मारचयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान् श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।